नारायणीयं दशकम् 1 सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावत्पादि साक्षात् गुरुपवनपुरे हन्दभाग्यं जनानाम् एवं दुर्लभ्य वस्तून्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति पदजनः श्रुत्रदैव स्फुटेयम् एदेदावद्वयं तु स्थिरतरमनसा विश्वपीडा महत्यै निःशेषात्मनमेनं गुरुपवनपुरा देशमेवाश्रयामः सत्वं यत्तत्पराप्यम् अबरिकलनतः निर्मलं तेन तावत् भूतेन्द्रियैस्सेव पुरति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वात् यदच्छादितपरसुखचित्कर्पनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगदमे निर्मल ब्रह्मसिन्धौ कल्लोलालसतुल्यं खलु विमलधरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकलैः वचः त्वत्कलास्वेव भूमन् निर्व्यापारो विनिष्कारणमजभजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति विलीना प्रकृतिरसति कल्पाभिकल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा तदासि स्वमहिमविभवा कुण्डवैकुण्ठरूपं तत्ते प्रत्यक्रतारातरललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृतिजनतृषां पूर्णपुण्यावतारं लक्ष्मी निःशङ्गलीलानिलयनम् अमृतस्यन्दसन्दोहमन्दः सिञ्जन् सञ्जिनदकानां वपुरनुकलये मारुदाकारनाथ कष्टाते सृष्टिश्रेष्ठा बहुधर भवकेतावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नोऽसे जीवा खदं वा मधुरतरमितं त्वत्त्वपुच्छिस्रसात्रं नेत्रैः श्रोत्रैः च पीत्वा परमरससुतां बोधिपूरे रमेरन्ने नम्राणां सन्निधत्ते सददमपि पुरस्तै अनप्यतिदानपि अर्धान् कामानजस्रं विदरति परमानन्दसान्द्रां गतिं च इदं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुत्रं तं चक्रवाडी त्रिममपि लशति व्यक्तमर्ति व्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनो भीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनाक् स्फीतभाग्या
त्वं चात्मा रामये वेदि अतुलगुणगणाधार चौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारिवीर्यं विमलमपि यशो निःस्पृहैक्षोभगीतम् अङ्गासङ्गा सदा श्री अखिलविदसिन क्वापि ते सङ्गवार्ता तत्त्वादाकारवासिन् मुरहर भगवत् सप्तमुख्याश्रयोऽसि।